श्री अंगारक कवचम अस्य श्री अंगारक कवच स्तोत्र महामंत्रस्य विरूपाक्ष ऋषिः अनुष्टुप् छन्दः अंगारको देवता अम्बीजं गम शक्तिः रं कीलकम् मम अंगारक ग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः आम अंगुष्ठाभ्याम नमः ईम तर्जनीभ्याम नमः ऊं मध्यमाभ्याम नमः ऐं अनामिकाभ्याम नमः ओं कनिष्ठिकाभ्याम नमः अह करतलकर पृष्ठाभ्याम नमः अंगन्यासः आम हृदयाय नमः ईं शिरसे स्वाहा ऊं शिखायै वषट् ऐं कवचाय हुं ॐ नेत्रत्रयाय उषट् अह अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः ध्यानम् नमाम्यङ्गारकं देवं रक्ताङ्गं वरभूषणं जानुस्तं वामहस्ताभ्यां चापेषु वरपाणिनं चतुर्भुजं मेषवाहं वरदं वसुधाप्रियं शक्तिशूलकदा खड्गं ज्वालापुञ्जोद्वकेशकं मेरुं प्रदक्षिणं कृत्वा सर्वदेवात्मसिद्धिदं कवचम् अंगारकशिरो रक्षेत् मुखं वै धरणीसुतः कर्णौ रक्ताम्बरः पातु नेत्रे मे रक्तलोचनः नासिकां मे शक्तिधरः कण्ठं मे पातु भौमकः भुजौ तु रक्तमाली च हस्तौ शूलधरस्तथा चतुर्भुजो मे हृदयं कुक्षिं रोगापहारकः कटिं मे भूमिजः पातु ऊरु पातु गदाधरः जानुजङ्गे कुजः पातु पादौ भौमः सदा मम सर्वाणि यानि चाङ्गानि रक्ष्मेन्मेन्मेषवाहनः यैदं कवचं दिव्यं सर्वशत्रुविनाशनं भूतप्रेतपिशाचानां नाशनं सर्वसिद्धिदं सर्वरोगहरं चैव सर्वसंपत्प्रदं शुभं भुक्तिमुक्तिप्रदं नूनां सर्वसौभाग्यवर्धनम् ऋणबन्धनमुक्तिर्वै सत्यमेव न संशयः स्तोत्रपाठस्तु कर्तव्यो देवस्याग्रे समाहितः रक्तगन्धाक्षतैः पुष्पैर्धूपदीपगुडोदनैः मङ्गलं पूजयित्वा तु मङ्गले अहनि सर्वदा ब्राह्मणान् भोजयेत् पश्चाश्चतुरो द्वादशाथवा अनेन विधिना यस्तु कृत्वा व्रतमनुत्तमम् व्रतं तदेवं कुर्वीत सप्तवारेषु वा यदि तेषां शस्त्राण्युत्पलानि वह्निश्याश्चन्द्रशीतलः
न चैनम व्यदयम् त्यस्माम् मृगपक्षि गजादयः महां दतमसे प्राप्रे मार्तांडस्योदयादिव विलयं यान्ति पापानि शतजन्मार्जितानि वै इति अंगारक कवचः।